सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। वरद्वयम्। पुरा कस्मिंश्चित् देशे कश्चन राजा आसीत्। तस्य समीपे केनचित् तपस्विना दत्तः विशिष्टः खड्गः आसीत्। तस्य खड्गस्य कारणतः सः सर्वेषु अपि युद्धेषु जयं लभते स्म। तस्मात् सर्वदा युद्धचिन्तनं करोति स्म सः। विशिष्टखड्गकारणतः कोऽपि तं जेतुं तु न शक्नोति स्म। इदं ज्ञातवान् असूयापरः कश्चन राक्षसः राज्ञः निद्रासमये विना शब्दम् आगत्य उपायेन खड्गम् अचोरयत्। तस्मात् राजा शक्तिहीनः जातः। अतः राक्षसः तं कारागृहे अस्थापयत्। कारागृहे राजा स्वेन प्राप्तां दुर्गतिं स्मरन् परितपति स्म। एकस्यां रात्रौ राज्ञः स्वप्ने कदाचित् देवी प्रत्यक्षा जाता। सा अवदत्, हे राजन्, अलम्भयेन आगामिषु दिनेषु उत्तमः खड्गः त्वया प्राप्स्यते इति। कुत्र, कथम् इति प्रष्टुं राजा यावत् उद्युक्तः तावता एव सा देवी अदृश्या अभवत्। इतोपि कानिचन दिनानि अतीतानि। पुनरपि देवी प्रत्यक्षीभूय, अयि राजन्, आगामिषु दिनेषु तव पुत्रः जनिष्यते। तेन तव सौभाग्यं सिद्धं भविष्यति इति अवदत्। पुत्रः कदा जनिष्यते इति राजा यावत् प्रष्टुमुद्युक्तः तावता देवी अदृश्या अभवत्। द्वित्राणां वर्षाणाम् अनन्तरं राक्षसः राजानं बन्धमुक्तम् अकरोत्। तव राज्ये विद्यमानाः खड्गाः अन्यानि आयुधानि च मह्यं दातव्यानि इति आदिष्टवान् सः। राज्ञा अनन्यगतिकतया एतत् अङ्गीकृतम्। कारागारात् बहिः आगतः राजा प्रजानां समीपे विद्यमानानि सर्वविधानि आयुधानि अपि सङ्गृह्य राक्षसाय अर्पितवान्। सन्तुष्टः राक्षसः, त्वया युद्धं न करणीयम् इति उद्देशेनैव मया एतानि आयुधानि वशीकृतानि। त्वया पुनः आयुधानां निर्माणाय प्रयासः न करणीयः इति उक्त्वा ततः अदृश्यः अभवत्। तदनन्तरम् एकस्मात् वर्षात् प्रागेव राज्ञी पुत्रं प्रसूतवती। तस्मिन्नेव दिने राज्ञा कश्चन अपूर्वः खड्गः प्राप्तः। राजा कृतज्ञतापूर्वकं देवीं स्मरन् तां पूजयित्वा तस्याः जपं कृतवान्। तदा देवी प्रत्यक्षीभूय, राजन्, त्वया प्राप्तः एषः खड्गः युद्धाय न, अपि तु शान्तिपालनाय उपयोक्तव्यः। देशे शान्तिसुखादिकम् अस्ति चेदेव राज्ञः कीर्तिः। राज्यविस्तारणाय प्रयासः रक्तपातस्य कारणम्। अतः तं प्रयासं परित्यज्य देशे शान्तिस्थापनाय प्रयासं कुरु इति उक्त्वा अदृश्या अभवत्। एतत् अङ्गीकुर्वन् राजा युद्धचिन्तनं पूर्णतः परित्यज्य देशहितकार्ये निरतः अभवत्।